मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। अनन्तरं किं सूत्रं वर्तते? पुमक्खय्यं परे इति। अंपरे खयि पुं शब्दस्य रुः स्यात् इति। अत्र त्रिपदात्मकं सूत्रमिदं पुमः खयि अंपरे इति। अंपरे खयि पुं शब्दस्य रुः स्यात्। अत्रापि पुमक्कयं परे इति सूत्रे इदमपि रुप्रकरणस्थ सूत्रं वर्तते। अंपरे इत्यस्य एवं विग्रहः भवति। अम् परः यस्मात् सः अंपरः तस्मिन् अंपरे इति। अत्र उदाहरणं भवति पुंस्कोकिलः इति। सूत्रस्य अयमभिप्रायः अंपरे खयि पुं शब्दस्य रुः स्यात्। मतुवसो रुः सम्बुद्धौ इति सूत्रेण रुः इत्यनुवर्तते। तथा च अंपरे खयि पुं शब्दस्य रुः स्यात् इति। तथा च अत्र पुं कोकिलः इत्यर्थे। पुं कोकिलः इत्यवस्थायां कोकिलः इत्यत्र ककारः तावत् खैवर्णः, तस्मात् परे ओकारः विद्यते, सः अं वर्णः। तथा च अंपरे खैवर्णः नाम को इति वर्णः भवति। तथा च कोकिलः इत्यत्र विद्यमान को वर्णः अंपरे खैवर्णः भवति। अतः पुं इत्यत्र पुमः पुं शब्दस्य रुः स्यादित्युक्तत्वात् ऋकारः ऋत्वं भवति। अत्र पुं इति शब्दस्य ऋत्वे प्राप्ते अलोन्त्यस्य इति परिभाषया अन्त्ये विद्यमान मकारस्य भवति। तथा च मकारस्य भवति चेत् तदा किं भवति? पुरु कोकिलः इति रूपं भवति। इदं रुप्रकरणस्थं सूत्रं। तथा च अत्र रुप्रकरणे यदि ऋत्वं भवति चेत् पूर्वोक्तरीत्या अत्रानुनासिकः पूर्वस्य तु वा इति, अनुनासिकात् परोनुस्वारः इति रूपद्वयम्। अर्थात् अनुनासिकः अपि भवति, अनुस्वारः अपि भवति। तथा च पुंरु कोकिलः पुंरु कोकिलः इति भवति। अत्र इदानीं किं भवति इत्युक्ते पुंरु इत्यत्र विद्यमान रेफस्य खरवसानयोः विसर्जनीयः इति विसर्गः भवति। तथा च विसर्गः भवति चेत् तदा किं भवति? पुंहुः पुंहुः इत्यादि रूपं भवति। तथा अत्र इदानीं प्रश्नः भवति, अत्र विसर्गः विद्यते खलु, सः विसर्गः तस्य विसर्गस्य किं भवति इत्युक्ते तस्य विसर्गस्य षत्वं भवति इति। विसर्गस्य कुतः इत्युक्ते तत्र पश्यतु, तत्र विसर्गः विद्यते, तत्र सूत्रं वर्तते इदुदुपदस्य च प्रत्ययस्य इति सूत्रम्। इदुदुपदस्य इत् उत् उकारः वा इकारः वा उपधा भवति चेत् तदा किं भवति इत्युक्ते विसर्गस्य षत्वं भवति। कीदृशविसर्गस्य? अप्रत्ययस्य विसर्गस्य इति। तथा च अप्रत्ययस्य विसर्गस्य षत्वं भवति इत्युक्तत्वात् अत्र षत्वं प्राप्तं। परन्तु अत्र किञ्चित् शास्त्रविषयं वदति, भोः तत् कथं भवति अत्र षत्वम् इति। कुतः इत्युक्ते अत्र अप्रत्ययस्य इत्युक्तवन्तः, अप्रत्ययस्य इति। परन्तु पुंरु इत्यत्र विद्यमान रेपः तस्य विसर्गः आगतः, सः विसर्गः न प्रत्ययावयवस्य विसर्गः वर्तते, किन्तु तत्र प्रकृतेः अर्थात् तत्र प्रत्ययः नास्ति, अतः तत्र न भवति, तत्र प्रत्ययः वर्तते इति। प्रत्ययः नास्ति चेत् भवति, परन्तु तत्र प्रत्ययः वर्तते इति कथयति। तत् कथम् इत्युक्ते तत्र कथयति, पूञ्इति धातुः वर्तते। पूञ्इति धातुः, पूञ्यधातोः पूञ्यो डुम्सुन् इति किञ्चित् औणादिकं सूत्रं भवति।
औणादिकं सूत्रं पून्यो डुम्सुन् इति डुम्सुन् इति कश्चन प्रत्ययः भवति डुम्सुन् इति तत्र डुम्सुन् इति प्रत्यये किं भवति इत्युक्ते डुम्सुन् उन् इति लोपः भवति उन् इत्यत्र नकारः हलन्त्यादिसूत्रेण भवति एवं उकारः उच्चारणार्थः तथा च डुम्सु इति भवति डुम्सु इति तत्रापि किं भवति इत्युक्ते डुम्सु इत्यवस्थायां किं भवति डकारः लोपः भवति तत्र डकारः तथा च डकारस्यापि यदि लोपः भवति तदा किं भवति उम्सु इति भवति उम्सु इत्यवस्थायां तत्र सकारस्यापि लोपः भवति संयोगान्तत्वात् तथा च तत्र किं भवति इत्युक्ते उम् इति भवति उम् इति उम् इत्यवस्थायां किं भवति इदानीं उम् इत्यवस्थायाम् अर्थात् उम्सु नैव तत्र सकारस्य लोपः न भवति उम्सु इत्येव वर्तते इति मन्यताम् उम्स् इति तत्र उम्स् इति अवस्थायां तत्र किं भवति तत्र उम्सु इत्यस्ति खलु उम्सु इत्यवस्थायां डित् अर्थात् डुम्सुन् इत्यत्र डकारः लोपः कृतः तस्य लोपः भवति तथा च लोपे कृते तदा किं भवति इत्युक्ते डित् परे इदानीं डित् प्रत्ययः वर्तते तथा च डित् प्रत्यये परे पूर्वस्य लोपः भवति उपदा लोपः भवति इति तथा च पूर्वस्य अज्वर्णस्य लोपः पूञ् इत्यत्र विद्यमान पू इत्यस्ति खलु ऊकारस्य लोपः भवति तथा च तत्र पु इति भवति तदा पुंसु इति भवति पुंसु इति तथा च पुंसु इत्यवस्थायां तदा किं भवति इत्युक्ते पुम् इति पुम् इत्यस्ति तथा च पुम् इत्यवस्थायाम् इदानीं कः अत्र पुम् इत्यत्र मकारः प्रत्ययावयवः सञ्जातः प्रत्ययावयवत्वात् अत्र किं भवति इदुदुपदस्य च प्रत्ययस्य इति सूत्रेण तत्र षत्वं न भवति कुतः अप्रत्ययस्य षत्वम् इत्युक्तवन्तः परन्तु अत्र प्रत्ययषत्वं प्रत्ययः विद्यते प्रत्ययावयवः अतः तत्र षत्वं न भवति इति भोः तत्र कथयति भोः पश्यन्तु अत्र अस्माकं व्याकरणशास्त्रे तावत् पक्षद्वयं वर्तते पक्षद्वयम् अर्थात् व्युत्पत्तिपक्षः अव्युत्पत्तिपक्षः इति अर्थात् सर्वे शब्दाः अपि व्युत्पन्नप्रातिपदिकाः इति केचन कथयन्ति सर्वेपि औणादयस्तु मन्यन्ते किमित्युक्ते सर्वे अव्युत्पन्नप्रातिपदिकाः इति अव्युत्पन्न अर्थात् व्युत्पन्नः अव्युत्पन्नः इत्यस्य अयमभिप्रायः यत्र अयं प्रकृतिः अयं प्रत्ययः इति विभागः भवति सः व्युत्पत्तिपक्षः इति इदानीम् उदाहरणार्थं राम इत्यस्ति राम इत्यस्य तत्र विभागः कर्तुं शक्यते कथमित्युक्ते रमुधातोः घञ् प्रत्ययः भवति रमु इति प्रकृतिः घञ् इति प्रत्ययः तथा च तत्र अयं प्रकृतिः अयं प्रत्ययः इति विभागं कृत्वा प्रदर्शयितुं शक्यते चेत् तत् स्थलं व्युत्पत्तिपक्षस्थलम् इति कथ्यते यत्र तावत् तत्र व्युत्पत्तिं प्रदर्शयितुम् अर्थात् अयं प्रकृतिः अयं प्रत्ययः इत्यादि व्युत्पत्तिप्रदर्शनं कर्तुं न शक्यते इत्यङ्गीकुर्वन्ति तत्सर्वमपि अव्युत्पत्तिपक्षः इत्यभिप्रायः तथा च अत्र पुमु इत्यत्र भवता तावत् डुम्सुन् इति प्रत्ययः आगतः इत्युक्तवन्तः यदि वयम् अव्युत्पत्तिपक्षं स्वीकुर्मः अर्थात् अयं प्रकृतिः अयं प्रत्ययः इति न वदामः तस्य शब्दस्वरूपमेव तथा वर्तते पुम् इति शब्दस्वरूपं वर्तते तत्र विभागः नास्ति इति सः पक्षः अव्युत्पत्तिपक्षः तथा च तादृशपक्षे तत्र इदुदुपदस्य च अप्रत्ययस्य इति षत्वं प्राप्तं सत्यं वा इति षत्वं प्राप्तं तदा षत्वे प्राप्ते तदा किं कथयति अयं भोः
षत्वे प्राप्ते तत्र अपवादवार्तिकं वर्तते सम्पुंकानां सो वक्तव्यः इति। सम्पुं पुमः विसर्गस्यापि सो भवति, सकारः भवति इति। तथा च सकारः आगत्य पुंस्कोकिलः इति रूपं भवति। यदि तु अत्र व्युत्पत्तिपक्षः इत्यङ्गीक्रियते, व्युत्पत्तिपक्षः, तदा इदुदुपदस्य च प्रत्ययस्य इति सूत्रं न आगच्छति। तं बाधित्वा, तत्सूत्रं बाधित्वा कुप्पो कप्पौ च इति सूत्रं वर्तते। कुप्पो कप्पौ च अग्रे आगच्छति तत्सूत्रम् अस्मिन्नेव प्रकरणे। तथा च कुप्पो कप्पौ च इति कुप्पो कप्पौ च इत्यत्र जिह्वामूलीयः विधीयते। जिह्वामूलीयः वा जिह्वामूलीयम् अथवा उपद्मानीयं। तथा च जिह्वामूलीयम् आगच्छति इति। तथा च यदा व्युत्पत्तिपक्षः इति स्वीक्रियते तत्र तदा किं भवति, अप्रत्ययस्य इत्युक्तत्वात् तेन सूत्रेण षत्वं न भवति। तेन सूत्रेण अर्थात इदुदुपदस्य इति षत्वं न भवति। तत्सूत्रं बाधित्वा कुप्पो कप्पौ च इति जिह्वामूलीयं प्राप्तं। जिह्वामूलीये प्राप्ते तमपि अर्थात तत्सूत्रमपि बाधित्वा सम्पुंकानां सो वक्तव्यः इति सकारः भवति इत्यभिप्रायः। अवगतं वा? अवगतमिति मन्ये। तत्र एकदा वाक्यं पठामि, पश्यन्तु। पुमः कै अम्परे, अम्परे खयि, अम्परे खयि पुं शब्दस्य रुः स्यात् इति। व्युत्पत्तिपक्षे अप्रत्ययस्य, अप्रत्ययस्य इत्युक्ते इदुदुपदस्य च प्रत्ययस्य इति षत्वपर्युदासात्, व्युत्पत्तिपक्षे अर्थात यदि अव्युत्पत्तिपक्षः स्वीक्रियते तर्हि षत्वं भवति। यदि व्युत्पत्तिपक्षः स्वीक्रियते तर्हि अप्रत्ययस्य इति पर्युदासः भवति। पर्युदासः अर्थात तत्सूत्रं न आगच्छति। तत्सूत्रं बाधित्वा कप्पयोः प्राप्तौ, कप्पयोः इत्युक्ते जिह्वामूलीयं प्राप्तम्। एवं पुंस्पुत्रः इत्यत्र उपद्मानीयं प्राप्तं तत्र। तथा च तं बाधित्वा किं भवति, सम्पुंकानाम् इति सकारः भवति। यदि अव्युत्पत्तिपक्षः भवति, अव्युत्पत्तिपक्षे तु षत्वप्राप्तौ षत्वं भवति चेत् तदा सम्पुंकानाम् इति सः पुंस्कोकिलः, पुंस्कोकिलः, पुंस्पुत्रः, पुंस्पुत्रः इति। अम्परे किम्, अवगतं खलु सर्वत्र? अम्परे किम्, अम्परे अर्थात एवमेव वदतु। अम्परे खयि इति किमर्थम्, अर्थात खयि परे इत्येव अस्तु इति चेत् तर्हि किं भवति, पुंक्षीरम् इति। पुंक्षीरम् अत्र यद्यपि खैवर्णः वर्तते, ककारः एवं शकारः, कषयोर्योगे क्षः, सः क्ष इति वर्णः कश्चन अन्य एव वर्णः इति न स्वीकर्तव्यः। संयुक्ताक्षरः विद्यते, संयुक्ताक्षरं विद्यते। तत् ककार एवं शकार, मूर्धन्यशकारः, अनयोः योगे क्ष इति भवति। तथा च पुंक्षीरम् इत्यस्ति। तत्र खैवर्णः वर्तते परन्तु अम्परकत्वं नास्ति, अम्परकत्वं नास्ति। तथा च अम्परे खै यदि एवं नोच्यते तर्हि तत्रापि किं स्यात्, ऋत्वादिकं स्यात्, परन्तु न इष्टं तत्र। अतः तत्र अम् इत्युक्तवन्तः, नो चेत् तत्रापि स्यादिति। खै इति किं, पुंदासः। अत्र दासः इत्यत्र आकारः अं वर्णः विद्यते, अम्परकत्वं विद्यते, परन्तु खैवर्णः नास्ति, दकारः न खैवर्णः। तथा च तत्रापि ऋत्वादिकं स्यात्, तन्मा बोधिति तत्र खै इति उक्तवन्तः इत्यभिप्रायः। ख्याङ्गादेशे न, ख्याङ्गादेशे अर्थात् यद्यपि चक्षिणः ख्याङ् इति किञ्चित् सूत्रम्, अर्थात् चक्षिङ् व्यक्तायां वाचि इति धातोः ख्याङ् इत्यादेशः भवति। तदा अपि ख्याङ् इत्यवस्थायामपि तत्र इदं न भवति, अर्थात् ऋत्वादिकं न भवति इति वार्तिकं वक्ति। ख्याङ्गादेशे न पुंख्यानम् इति। पुंख्यानम् इत्यत्र तत्र यद्यपि पुमक्कयं परे इति सूत्रेण ऋत्वं स्यात्, परन्तु तत्र वार्तिकेन निषिध्यते इति कृत्वा तत्र न भवति इत्यभिप्रायः। अवगतं वा?
अनन्तरं नश्चव्यप्रशान् इति नश्चव्यप्रशान् अम्परे छवि नकारान्तस्य तत्र नश्चव्यप्रशान् इत्यस्य नः छवि अप्रशान् इति त्रिपदात्मकम् एवं पदच्छेदः एवं भवति तथा च नः छवि अप्रशान् इति तत्र किं भवति अम्परे अत्र पुमक्कय्यम्परे इति सूत्रेण अम्परे इत्यनुवर्तते तथा च अम्परे छवि इति सूत्रे वर्तते नः इति नकारान्तस्य षष्ठी विभक्तिः तथा च नकारान्तस्य पदस्य रुः स्यात् पदस्य इत्यधिकृतं तथा च पदस्य रुः स्यात् इति तथा च किं भवति इदानीं न तु प्रशान् शब्दस्य प्रशान् इति शब्दस्य न भवति इत्यभिप्रायः तस्य उदाहरणं पश्यामः शार्ङ्गिन् इत्यस्ति शार्ङ्गिन् छिन्दी इति शार्ङ्गिन् इत्यवस्थायां छिन्दी इत्यत्र अम्परे छौ वर्णः नाम अत्र इकारः चकारोत्तर इकारः अं वर्णः छकारः छौ वर्णः वर्तते अम्परे छवि पदान्तस्य नकारस्य शार्ङ्गिन् इत्यत्र पदान्तनकारः विद्यते इति कृत्वा तस्य ऋत्वं भवति अनेन सूत्रेण इदमपि ऋत्वप्रकरणस्थं वर्तते तथा च रुः इति मतुवसोरुः सम्बुद्धौ इत्यनुवर्तते तथा च किं भवति अत्र शार्ङ्गिर् इति यदा ऋत्वं भवति तदा पूर्वोक्तसूत्राणि सूत्रद्वयं भवत्येव अत्र अनुनासिकः पूर्वस्य तु वा अनुनासिकात् परोनुस्वारः इति तथा च तत्र किं भवति शार्ङ्गिर् इति तत्र एतादृश अवस्थायां तत्र किं भवति करवसानयोः विसर्जनीयः इति विसर्गः भवति यदा विसर्गः भवति तदा विसर्जनीयस्य सः इति सत्वं भवति सत्वं भवति चेत् तदा स्तोश्चुनाश्चुः इति सूत्रेण सकारतवर्गयोः शकारचवर्गाभ्यां योगे ष्टुः स्यात् अर्थात् तत्र स्तुत्वं भवति तथा च श्चुत्वं भवति चेत् तदा किं भवति सकारस्य शकारः भवति शार्ङ्गिश्चिन्दी इति रूपं भवति एवं शार्ङ्गिंश्चिन्दी इति अनुनासिकपक्षे अनुस्वारपक्षे इति रूपद्वयं भवति एवमेव चक्रिन्स्त्रायस्व इति चक्रिन् इत्यत्र तावत् स्त्रायस्व इत्यस्ति चक्रिन्स्त्रायस्व इत्यत्र तत्र सकारः वर्तते परे तावत् तकारः वर्तते तत्र ष्टुत्वं न भवति शकार चवर्ग योगः नास्ति इति कृत्वा तत्र ष्टुत्वं न भवति सर्वमपि भवत्येव विसर्जनीयस्य यशः इति पर्यन्तं सर्वं भवति इत्यभिप्रायः पदस्य इति किं पदस्य इति किमर्थम् उक्तवन्तः अर्थात् पदस्य पदान्तस्य नकारस्य इति किमर्थम् इति प्रश्नः नो चेत् हन्ति इत्यत्र हनति इत्यस्ति हनति इत्यत्र नकारः यः वर्तते सः पदान्तनकारः न पदमध्ये विद्यमाननकारः नो चेत् तत्रापि किं स्यात् ऋत्वादिकं स्यात् तन्मा भूदिति तत्र एवम् उक्तवन्तः एवम् अम्परे किम् इति संस्थरुः इति संस्थरुः तत्र सरुः इत्यस्ति तकारः सकारः अकारः एवं रुः सरुः इति सरुः नाम तस्य अर्थः कः इति न जानीमः इति कृत्वा स एव लिखति खड्गमुष्टिः इति खड्गस्य मुष्टौ यदि स्थापयामः तदा खड्गमुष्टिः भवति खलु तस्य सरुः इति नाम तथा च तत्र किं भवति सन् सरुः इत्यवस्थायाम् अम्परकत्वं नास्ति तत्र छौवर्णः वर्तते छौवर्णस्य सत्वेपि अम्परकत्वं नास्ति अम्परे छवि सकारः वर्तते सकारः न अं वर्णः भवति अतः तत्रापि नकारस्य ऋत्वादिकं स्यात् तन्मा भूदिति तत्र नोक्तवन्तः एवम् अप्रशान् किं प्रशान् शब्दस्य न भवति इति किमर्थम् इत्युक्ते प्रशान् तनोति तत्र न भवति यदि अप्रशान् इति न वदामः तत्रापि प्रशान् शब्दस्यापि किं स्यात् ऋत्वादिकं स्यात् अत्र अनुनासिका इत्यादि अपि स्यात् तन्मा भूदिति तत्र न इष्टम् अस्माकम् अतः तन्मा भूदिति तत्र न भवति इत्युक्तवन्तः अवगतं वा अनन्तरं सूत्रं नृन् पे इति नृन् इति नृनः इति षष्ठी तत्र यद्यपि लुप्तषष्ठीकं पदं तथा च षष्ट्याः अर्थः एव स्वीक्रियते नृन् पे
नृन् अर्थात नृन् इत्यस्य रुः इति मतुवसोरुः सम्बुद्धौ इत्यनुवर्तते तथा च रुः स्यात् वा पकारे परे इति पकारे परे तथा च तत्र विकल्पेन पकारः ऋत्वं भवति इत्यभिप्रायः तत्र विकल्पः इति कथं लब्धम् इत्युक्ते उभयतर्क्षु इति सूत्रं वर्तते उभयतर्क्षु इत्यत्र उभयता इत्यस्ति उभयता इत्यत्र विद्यमान उभयता इत्यनुवर्तते उभयता नाम उभयमपि भवति इति अर्थात् तत्र ऋकारः भवति न भवति इति तथा च विकल्पः इति ज्ञायते तथा च नृन् इत्यस्य रुः स्यात् वा पकारे पकारे परे इत्यर्थः तथा च तत्र किं भवति इदानीं नृन् पाहि इत्यस्ति नृन् पाहि तत्र नकार अर्थात नृन् इत्यस्य इत्युक्ते सम्पूर्णस्य न भवति अलोन्त्यस्य इति परिभाषया अन्त्यस्य भवति तथा च नृन् इत्यस्य इत्यत्र नकारस्य ऋत्वं भवति तथा च नृर् इति भवति नृर् पाहि इत्यभवत् एतादृश अवस्थायां कुप्पोः कप्पौ च इति सूत्रेण खवर्गे पवर्गे च परे विसर्जनीयस्य क्रमात् जिह्वामूलीय उपद्मानीयौ स्तः इति चाद्विसर्गः विसर्गः अपि भवति तथा च पूर्वमुक्तमासीत् अर्धविसर्गसदृशः जिह्वामूलीय उपद्मानीयौ इति तत्र उक्तवन्तः अर्धविसर्गसदृशौ जिह्वामूलीय उपद्मानी तथा च ककारे परे तदा कवर्गे पवर्गे च परे विसर्जनीयस्य क्रमात् जिह्वामूलीय उपद्मानीयौ स्तः तथा च नृर् इत्यत्र पूर्वोक्तरीत्या अत्र अनुनासिकः पूर्वे स्थितो वा अनुनासिकात् परोनुस्वारः इत्यादिकं भवत्येव रुप्रकरणस्तत्वात् अनन्तरं किं भवति तत्र विद्यमान रेपस्य करवसानयोः विसर्जनीयः इति विसर्गे कृते तत्र विसर्गस्य तदा किं भवति कप्पौ भवति कप्पौ अर्थात् यदि पवर्गः भवति चेत् उपद्मानीयः भवति उपद्मानीयः भवति इति कृत्वा तत्र उपद्मानीयः आगतः अनन्तरं तत्र किञ्चित् व्याख्यानं वर्तते तत् श्वः पश्यामः एवं हरये नमः।